श्रीमन्महागणाधिपते ओं श्री लक्ष्मीनारायणाभ्यां श्री वाणी हिरण्यगर्भाभ्यां सची पुरंदराभ्यां माता पितृचरणकमलेभ्यो इष्टदेवताभ्यो कुलदेवताभ्यो वास्तुदेवताभ्यो ग्रामदेवताभ्यो स्थानदेवताभ्यो सर्वेभ्यो देवेभ्यो सर्वेभ्यो ब्राह्मणेभ्यो सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ओं कपिलो गजकर्णकः पूर्णाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यावणे शृणुयादवे यावणे विवाहे च प्रविशे नरकमे ततः सङ्ग्रामे सङ्कटस्यैव विघ्नस्तस्य न जायते शुक्लां भरतरं देवं सतिवर्णं चतुर्भुजां प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सिद्धार्थसिद्ध्यर्थं पूजितो या सुरासुरः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। मङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते प्रकार्येषु नास्ति तेषां मङ्गलम् ईशानदेशो भगवान् मङ्गलाय तन्महे तदैवलग्नं सदनं तदेवे तारावलं चन्द्रवलं तदेवे विद्यावलं देववलं तदेव लक्ष्मीपदे ते दिवं स्मरामि यावत्तेषां यस्तेषां पदस्तेषां पराजयः येषामन्दिवरस्यामो हृदयसो जनार्दनः यत्र योगी यत्र पार्थधनुर्धरः तत्र देवदेवो भवति भवानी धर्मधर्मवान् याथचिन्तन्तो मां मे जना प्रभासते येषां निद्रावियुक्तानां योगक्षेमं महाम्यः स्मृते सकलकल्याणं भाजनं यत्र याह्यते पुरुषं प्रभजं नित्यं प्रजापति शरणं भरे ईश्वरं वकार्ये स्त्रोत्रस्ते भुवनेश्वरः देवादिगन्धनादित्यं प्रकटेशां जनार्दनः विश्वपेशं माधवं दण्डिं दण्डपाणिं च भैरवं गङ्गा भवानी मणिकर्णिका वक्रतुण्ड महाकाये कोटि सूर्यसमप्रभा सर्वं कुरुमे देव सर्वकार्येषु सर्वदा विनायकं गुरुभानु ब्रह्मा विष्णु महेश्वरा सरस्वती प्रणम्यादौ सर्वकार्यात् सिद्धये यजमानस्य सर्वकार्यार्थ सिद्धये अथ संकल्प